ओम मुनित्रयं नमस्कृत्य धृतिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तषष्टितमः पाठः अथवा सप्तषष्ठः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ वयं पतिस्समास एव इति सूत्रं पठितवन्तः। तत्र पतिशब्दः समासे एव घिसंज्ञः स्यात् इति अर्थः सूत्रस्य दृष्टः। पत्ये इति रूपं तत्र साधितं चतुर्थी एकवचने तृतीयान्तमपि तत्र उक्तं पत्या इति। नाम यत्र यत्र विशेषः तानि तानि रूपाणि एव मूले तत्र उक्तानि वर्तन्ते। पत्या पत्ये सम्यक्। ततः पत्युः इति। पत्युः पतीनां पत्यौ एवं खलु। तत्र समासः नास्ति, अतः घिसंज्ञा अपि पतिशब्दस्य न भवति। घिसंज्ञा यदि न भवति तर्हि घिसंज्ञाम् आश्रित्य यानि कार्याणि उक्तानि सन्ति अथवा पठितानि तानि न प्रवर्तन्ते इति भावः। ततः तत्र ज्ञातं यत् समासे तु भूपतये, नाम समासे तु घिसंज्ञा भवत्येव। पतिः समासे एव घिसंज्ञकः भवति इति नियमितत्वात्। ततश्च तत्र घेर्ङिति आङ्गोनास्त्रियाम् इत्यादीनां प्रवृत्तिः भवत्येव इति पठितं। तदनन्तरं कतिशब्दविषये अस्माभिः विमर्शः आरब्धः। तत्रोक्तं कतिशब्दः नित्यं बहुवचनान्तः, नित्यतया बहुवचने एव अस्य प्रयोगः क्रियते, बहुवचनान्ततया एव अस्य प्रयोगः भवति इति। तत्र षड्भिहोलुक् इत्यादीनि सूत्राणि अग्रे वक्ष्यन्ते। तदर्थं संज्ञाविधायकं सूत्रम् अस्माभिः आदौ पठितं। नाम षट्संज्ञा कार्यमग्रे वक्ष्यते, तदर्थं संख्यासंज्ञादौ ज्ञातव्या भवति। अतः संख्यासंज्ञाविधायकं बहुगणवतुरितिसंख्या इति सूत्रं तत्र अस्माभिः आरब्धं। तत्र सूत्रार्थः उक्तः, एते संख्यासंज्ञाः स्युः। नाम बहुगणवतु अपि च डति। वतुडति प्रत्ययौ भवतः, अतः प्रत्ययान्तानामेव अत्र ग्रहणं करिष्यते, अथवा प्रत्ययान्तशब्दानामेव, नाम वतुप्रत्ययान्तानाम् अपि च डतिप्रत्ययान्तानामेव अत्र ग्रहणं करिष्यते इति। एवं खलु। अतः प्रकृते तत्र एतेषां संख्या इति संज्ञा भवति इत्युक्तं। तत्र व्याख्यायां विशिष्टः विचारः कश्चन आरब्धः। तत्र यद्यपि बहवः पक्षाः अस्माभिः पठिताः, नाम प्रकृते वतुपः वत् अवशिष्यते तर्हि वतुवेव स्वीक्रियते, वति न स्वीक्रियते इति विचारोऽपि तत्र कृतः। पुनश्च प्रकृते बहुशब्दः यः वर्तते सः त्रित्वादिवाचकः एव भवति, वैपुल्यसङ्घवाचकस्तु न भवति। संख्यायते अनया इति संख्यायते अनवर्थसंज्ञाविज्ञानात्। एवं किल। ततः अस्माभिः तत्र विशिष्य विचारः क्रियमाणः आसीत् गतपाठे, यत् संख्यायाः क्रियाभ्याः वृत्तिगणने कृत्वसूचित्यनेन सूत्रेण यः कृत्वसूचितिप्रत्ययः विधीयते
सोऽयं प्रत्ययः तत्र येषां संख्यासंज्ञा उक्ता वर्तते सूत्रकारेण तेभ्य एव स्यात् बहुगणवतु डति। परन्तु 1 2 3 4 5 6 7 इत्यादयः ये संख्याशब्दाः तेभ्यः सः कृत्वसूचिप्रत्ययः न स्यात्। 1 2 3 इत्यादीनां संख्यासंज्ञाभावात्। संख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसूचि इत्यत्र च संख्यावाचकादेव कृत्वसूचः विधानात्। एवं खलु। तर्हि परन्तु अपेक्षितस्तु ताभ्यः अपि संख्याभ्यः कृत्वसूचप्रत्ययः याः संख्याः बहुगणवतु रूपाः न वर्तन्ते 1 2 3 तर्हि तत्र युक्तिः अस्माभिः चिन्त्यमाना अस्ति, विचारः क्रियमाणः अस्ति। तत्र पूर्वपक्षमादाय व्याख्यात्रा गतपाठे उक्तं ननु संख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसूचे इत्यादि संख्याप्रदेशेषु बह्वादीनामेव चतुर्णां ग्रहणं स्यात् न तु लोकप्रसिद्धसंख्यावाचकानामपि कृत्रिमयोः कृत्रिमकार्यसम्प्रत्ययः इति न्यायात्। ततश्च पञ्चकृत्व इत्यादि न स्यात् इति चेत् न संख्याया अतिजन्तायाः कन् इति चेत् न एतावत्पर्यन्तम् अस्माभिः पठितमासीत् संख्यायाः अतिशदन्तायाः कन् इति सूत्रस्य अर्थः उदाहरणञ्च अस्माभिः तत्र दृष्टम्। एतावान् विचारः अजन्तपुल्लिङ्गप्रकरणस्यास्य गते अस्माकं क्रमे गते 67तमे पाठे अस्माकं क्रमे 67तमः पाठः यः भवति तस्मिन् प्रवृत्तः। अधुना तावत् अस्माकीने क्रमे 68तमः पाठः अथवा 68 पाठः एषः अग्रे आरब्धो भवति। समीचीनं। तत्र कथयति एकवारं संख्याया अतिजन्तायाः कन् इत्यस्य उदाहरणं पुनः स्मरामः। पञ्चकः इति उदाहरणम् अस्माभिः तत्र साधितं। कथं कुतः इति चेत् तत्र पञ्चन् इत्यस्मात् शब्दात् कन् प्रत्ययः भवति आर्हीयेषु अर्थेषु। ते आर्हीयाः अर्थाः ठञधिकारे आर्हादगोपुच्छसङ्ख्यापरिमाणाट्ठक् इत्यतः पठिष्यन्ते। आर्हादगोपुच्छसङ्ख्यापरिमाणाट्ठक् इत्यतः आरभ्य तदर्हति एतावत्पर्यन्तं ये 12 प्रत्ययाः उक्ताः सन्ति ते येषु अर्थेषु उक्ताः वर्तन्ते ते अर्थाः आर्हीयार्थाः भवन्ति इति। पञ्चक इत्यत्रापि तथैव अस्ति, कन् इति प्रत्ययः। अस्तु, परन्तु सूत्रे अतिशदन्तायाः इति यद् विशेषणं दत्तं तत्रैव सर्वं समाधानं वर्तते। संख्यायाः नाम कीदृशसंख्यायाः कन् प्रत्ययः भवति इति चेत् या संख्या त्यन्ता नास्ति षदन्ता च नास्ति। त्यन्ताः संख्याः काः? ति अन्ते यासां भवति संख्यानाम् अथवा संख्याशब्दानां येषाम् 19 20 एवं खलु। अग्रे तत्र 70 80 90 एताः त्यन्ताः संख्याः। षदन्ताः 30 40 50 इमाः षदन्ताः संख्याः। तर्हि एभ्यः न भवति। तर्हि एतेभ्यः भिन्नाः याः संख्याः नाम 5 6 6 7 8 एवं किल। अथवा प्रकृते बहुगणवतुडतिसङ्ख्या इत्यत्र वा उक्ताः संख्याः सन्ति। तर्हि यदि 1 2 3 4 इत्यादीनां इत्यादीनां संख्यात्वं सूत्रकारस्य नेष्टं स्यात् तर्हि
संख्याया अतिशदन्तायाः कन् इत्यत्र अतिशदन्तायाः इति विशेषणमपि संख्यायाः इत्यस्य न युज्येत वा न वा। यतः बहुगणवतु डति एवं खलु। एषु तत्र बहुगणवतु एतत् संख्यात्रयं त्यन्तमपि नास्ति अपि च षदन्तमपि नास्ति। आम्, कति डति इति यदुक्तं तस्य कति इति एकः सिद्ध्यति, सः त्यन्ततया स्वीकर्तुं शक्यते, परन्तु अन्यास्तु तथा न सन्ति खलु। पुनः षदन्तानामपि निषेधः कृतः वर्तते। षदन्तास्तु आसु या षदन्ता तु आसु या कापि नास्ति संख्या, एवं किल। तर्हि यदि तत्र एक द्वि त्रि चतुर् इति लोके याः व्यवह्रियमाणाः सन्ति संख्याः, तासामपि संख्याशब्देन व्यवहारः नेष्टः अभविष्यत् सूत्रकारस्य, तर्हि तस्य अतिशदन्तायाः इति निषेधः एव व्यर्थः भवति स्म। अतः एतेन निषेधेन ज्ञायते यत् त्यन्ताः षदन्ताः अथवा तत्समाः याः अन्याः संख्याः एक इत्यतः आरभ्य परार्धहन्ताः वा, तासामपि संख्या शब्देन व्यवहारः अस्मिन् व्याकरणशास्त्रे ज्ञेयः इति। सम्यक्। अग्रे कथयति, तदेव पश्यन्तु। इदानीम् अग्रे पश्यन्तु। संख्यायाजन्तायाः कन् इत्यत्र इतः आरब्धव्यं वर्तते। इत्यत्र तिषदन्तपर्युदासबलेन, नाम तिषदन्तनिषेधबलेन, निषेधस्य प्रकारद्वयम् अस्माभिः पूर्वं चर्चितं वर्तते, भवन्तः जानन्ति एव। प्रसज्यप्रतिषेधः अपि च तत्र पर्युदासप्रतिषेधः, एवं खलु। कथयति षिदन्तपर्युदासबलेन संख्याप्रदेशेषु, संख्याप्रदेशाः ये वर्तन्ते तेषु कृत्रिमाकृत्रिमन्याया प्रवृत्तिज्ञापनात्, नाम ते संख्याप्रदेशेषु नाम 1 2 3 इत्यादिषु कृत्रिमाकृत्रिमन्यायस्य प्रवृत्तिः न भवति। कृत्रिमा संख्या का? बहुगणवतुडति संख्या इति। अकृत्रिमा का? या साक्षात् न कृता, या साक्षात् संख्याकोटौ न प्रवेशिता, अथवा संख्यासंज्ञा यस्याः संज्ञायाः नोक्ता, या लोके व्यवह्रियमाणा वर्तते। अतः तस्याः तामादाय शास्त्रीयं कार्यं यदा कर्तव्यं तदा कृत्रिमाकृत्रिमयोः तत्र कृत्रिमे एव कार्यसम्प्रत्ययः इत्यसौ न्यायः तत्र न प्रवर्तते। तत्र अतिशदन्तायाः इति प्रतिषेधः अथवा तत्र इति निषेधः एव तत्र ज्ञापकः भवति। कथयति न हि 20-30 कृत्रिमा संख्यासंज्ञा अस्ति इति। नाम 20 अपि च 30 इत्यादयः ये शब्दाः वर्तन्ते तेषां कृत्रिमा संख्यासंज्ञा नास्ति। यथा बहुगणवतुडति एतेषां संख्यासंज्ञा विशेषेण उक्ता, तद्वत् एतेषामपि कृत्रिमा संख्यासंज्ञा नास्ति, नाम न कृता वर्तते। न चैवं सति बहुगणवैयर्थ्यं शङ्क्यम्। तर्हि बहुगणवतुडति संख्या इत्येतेषां संख्यासंज्ञायाः किं प्रयोजनं? व्यर्थं खलु। कृत्रिमाकृत्रिमन्यायः एव संख्याविषये न प्रवर्त्स्यति, तर्हि पृथक्तया एतेषामेव संख्या संज्ञायाः कथने अथवा संख्यासंज्ञायाः करणे व्यर्थता खलु, प्रयोजनं नास्ति खलु। परन्तु तथा न शङ्कनीयं। कथयति तयोः निर्विषयपरिच्छेदकत्वाभावात् लोकसिद्धसंख्यात्वाभावात् इति। तयोः नियतविषयपरिच्छेदकत्वाभावेन, भावात् इति न भावेन,
तयोः नियतविषयपरिच्छेदकत्वाभावेन, नाम नियतविषयस्य परिच्छेदकत्वस्य अभावः वर्तते। नैव ततः पूर्वं मया एका पङ्क्तिः त्यक्ता। एतदुक्तं खलु, न हि 20-30 कृत्रिमा शब्दानां कृत्रिमा संख्यासंज्ञा अस्ति। अस्तु, एतदुक्तं। तदनन्तरं न चैवं सति बहुगणवैयर्थ्यं शङ्क्यं। बहु अपि च गण इति अनयोः द्वयोः शब्दयोः वैयर्थ्यविषये उच्यते। वतुडति इत्येतयोः न, बहु अपि च गण, एवं खलु। अनयोः वैयर्थ्यं सूत्रे न शङ्कनीयं। कस्मिन् सूत्रे? बहुगणवतुडतिसङ्ख्या इति सूत्रे वैयर्थ्यं न शङ्कनीयं। कुतः कथयति? तयोः नियतविषयपरिच्छेदकत्वाभावेन, एवं खलु। नाम कस्यचित् नियतस्य विषयस्य एव परिच्छेदकत्वम् अनयोः न वर्तते। त्रयाणां कृते एव बहु उपयुज्यते इति नास्ति। शतस्य कृते एव बहुशब्दः उपयुज्यते संख्यावाचकः इति नास्ति। कोटिजनेभ्यः बहुशब्दः प्रयुज्यते इति नास्ति। यथा त्रिशब्दः त्रयाणां कृते एव उपयुज्यते, 50 जनेभ्यः एव 50 शब्दः उपयुज्यते, तथा तादृशपरिच्छेदकत्वं बहु अपि च गणशब्दयोः नास्ति। तेन नाम नियत अर्थात् निश्चित विषयपरिच्छेदकत्वाभावेन लोकसिद्धसङ्ख्यात्वाभावात् इति। नाम लोकसिद्धसङ्ख्यात्वम् एतयोः न भवति। एतयोः नाम बहु अपि च गण इत्यनयोः शब्दयोः न भवति। गणशब्दविषयेपि तथैव वर्तते। गणः त्रयाणामपि भवितुमर्हति, 50 भवितुमर्हति, 100 भवितुमर्हति, ततः अधिकानामपि भवितुमर्हत्येव, एवं खलु। अतः लोके तयोः सङ्ख्यात्वं नास्ति इति कृत्वा तयोरपि सङ्ख्यात्वं तत्र भवतु इति एतदर्थं सूत्रे निवेशः कृतः वर्तते इति कथयति। अतएव भाष्ये एतत् सूत्रम् अतिदेशार्थं यदयम् असङ्ख्यां सङ्ख्या इत्याह, नाम अतिदेशाय इदं सूत्रं वर्तते। वस्तुतः बहुशब्दः संख्यावाचकः नास्ति, गणशब्दोऽपि संख्यावाचकः नास्ति, तथापि संख्याकोटौ सः प्रविशेत्, तस्मिन् संख्यात्वस्य अतिदेशः क्रियते शास्त्रीयकार्यस्य निर्वाहाय, एवं खलु। एतत् सूत्रम् अतिदेशार्थं वर्तते, नाम संख्याधर्मस्य अतिदेशः बहुगण इत्यनयोः क्रियते इत्युक्तं सङ्गच्छते। प्रायः सः अतिदेशः वतुबन्तस्य डत्यन्तस्य च अपि भवति। तस्य उदाहरणानि यदा आगमिष्यन्ति शास्त्रे तदा वयं द्रक्ष्यामः। कथयति इत्युक्तं सङ्गच्छते इत्यास्तां तावत्, नाम एवं रीत्या उक्तं सङ्गच्छते इति कश्चन विचारः बहुगणवतुलतिसङ्ख्या इति सूत्रमादाय यः कृतः सः पर्याप्तः भवतु इति। आस्ताम्। आं, तर्हि एतावता किं ज्ञातं? वयं कस्य शब्दस्य निर्माणं कुर्वन्तः स्मः, कं शब्दमादाय वयं एतं विशेषं पठन्तः स्मः इति चेत् कति इति शब्दमादाय विशेषं पठन्तः स्मः, एवं किल। तत्र कति इति शब्दात् जस् प्रथमविभक्तेः बहुवचने अथवा शस् द्वितीयाविभक्तेः बहुवचने वा प्रत्ययः अवगन्तव्यः। कति जस् इत्यवस्थायां तत्र कति इति भवति डत्यन्तम्। डत्यन्तस्य संख्यासंज्ञा भवति। तच्च उक्तं केन? बहुगणवतुडतिसङ्ख्या इत्यनेन। अतः कति जस् कति शस् इति वा उभयत्रापि कतिशब्दस्य संख्यासंज्ञा एतावता अस्माभिः पठिता वर्तते। कुतः? यतः अत्र डति प्रत्ययः भवति, एवं खलु। किमः संख्या परिमाणे डति च इति सूत्रमपि अस्माभिः व्याख्यायां पठितं। डित्वात् किम् इत्यस्य इम् इत्यस्य लोपः भवति, क अति कति इति सिद्धं भवति। समीचीनं। तर्हि कतिजस् अथवा कतिशस् इत्यवस्थायां कति इत्यस्य संख्यासंज्ञा एतावता अस्माभिः लब्धा वर्तते। बहुगणवतुडतिसङ्ख्या
इतः अग्रे विशेषः अग्रिमः द्रष्टव्यः। तत्र सूत्रम् अस्ति उच्यमानं। तच्च एवं डति च। डति इति तत्र प्रथमान्तं पदं भवति, नपुंसकलिङ्गे स्वीकर्तुं शक्यते। च इति अव्ययपदं भवति। समीचीनम्। प्रथमाध्यायस्य प्रथमपादस्य पञ्चविंशम् इदं सूत्रं भवति। व्याख्याता कथयति डति इति अविभक्तिको निर्देशः। आम्, एतेन नपुंसकलिङ्गेन, परन्तु पुंसि प्रथमायामेव इदं पदं स्वीकृतं वर्तते, परन्तु तत्र विभक्तेः लुक् जातः वर्तते, नाम विभक्तिः अत्र नास्ति, अविभक्तिकः अयं निर्देशः वर्तते। वस्तुतः अविभक्तिकः निर्देशश्चेत् तर्हि तु तत्र विभक्तिकल्पनापि न कर्तव्या, लुगादिकमपि न वक्तव्यम्। स्पष्टतार्थम् अविभक्तिकः निर्देशः सः कृतः, तावदेव। तत्र स्पष्टतार्थप्रयोजनत्वात् ऋषिः स्वतन्त्रः, अथवा निर्देशार्थं कदाचित् अविभक्तिकः निर्देशः अपि क्रियते। वयम् अग्रे अग्रे तथा बहुविधरीत्या प्रयोगान् द्रक्ष्यामः। भवतु। अग्रे कथयति प्रत्ययत्वात् तदन्तग्रहणं, प्रत्ययत्वात् तदन्तग्रहणम्। आम् आम्, नाम डति इति प्रत्ययः वर्तते, किमः संख्यापरिमाणे डति इत्यादिसूत्रेण डतिप्रत्ययः विधीयते। अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः इत्यस्याः परिभाषायाः उपस्थित्या डत्यन्तस्य अत्र ग्रहणं भवति इति भावः। समीचीनं। कथयति पूर्वसूत्रात् संख्या इत्यनुवर्तते इति। पूर्वसूत्रं नाम बहुगणवतु डतिसंख्या, ततः साक्षात् अग्रिममेव सूत्रमिदं भवति, वयं पश्यन्तः स्मः। षणान्ता षट् इत्यतः षडिति, षणान्ता षट् इत्यस्मात् षट् इत्यस्य अनुवर्तनं भवति। तदाह डत्यन्तेति, मूले पश्यन्तु, डत्यन्ता संख्या षट् संज्ञा स्यात् इति। नाम डत्यन्ता या संख्या भवति सा संख्या षट् संज्ञा भवति इति। एवं किल, तस्याः षट् संज्ञा भवति इति। सम्यक्। अतः प्रकृते कति इत्यस्य, डत्यन्तशब्दः कति इति, तस्य च बहुगणवतु डतिसंख्या इत्यनेन संख्याशब्दः विहिता, तस्य डत्यन्तत्वं वर्तते इति कृत्वा डति च इत्यनेन सूत्रेण षट् संज्ञा विहिता। सम्यक् कथयति संख्येति किं पतिः नाम तत्र संख्यात्वमपि तस्य गम्यमानं स्यात् इति। एवं किल, केवलः प्रत्ययः एव अन्ते पर्याप्तः नास्ति, वा न वा? तस्य संख्यात्वमपि अपेक्षितं। यथा इदानीं वयं पति इति शब्दं विचारयामः। पति इत्यत्र पा धातुः भवति। तत्र पा धातोः डतिप्रत्ययः कृतः भवति, पारक्षणे इत्यस्मात् डतिप्रत्ययः, तस्यापि अति इति अवशिष्यते। परन्तु पतिशब्दः संख्यावाचकः न भवति। संख्यार्थे पतिशब्दः न व्यवह्रियते। डति प्रत्ययान्तः सः भवतु नाम, किञ्च किमः संख्यापरिमाणे डति च इत्यनेन तत्र डतिप्रत्ययः न, सः भिन्नः डतिप्रत्ययः, औणादिकः डतिप्रत्ययः, वा न वा? अतः तत्र विद्यमानः डतिः भिन्नः, सः न संख्यार्थे विहितः इति कृत्वा तत्र पतिशब्दस्य डत्यन्तत्वात् डति च इत्यनेन षट् संज्ञा न भवति।
यतः डतिप्रत्ययः समानः स्यात् अर्थभेदः वर्तते। किमः संख्या परिमाणे डति च इत्यनेन डतिप्रत्ययः प्रतिशब्दान् न उच्यते। तत्र तु व्युत्पत्तिपक्षमाश्रित्य औणादिकः डतिप्रत्ययः उच्यते इति भावः। समीचीनम्। आम्, तर्हि कति अस् अथवा कति शस् इत्यवस्थायां कति इत्यस्य षट् संज्ञा अपि लब्धा। षट् संज्ञा संख्यामपेक्षते इति कृत्वा कति इत्यस्य संख्यासंज्ञा आदौ अस्माभिः बहुगणवतुडतिसंख्या इत्यनेन विहिता। अस्तु, षट्संज्ञया किं कार्यं, प्रयोजनं किम् इति चेत् तद् अग्रिमविवरणस्य पठनेन ज्ञास्यते। तत्र कथयति, अथ षट्संज्ञा कार्यं लुकं वक्ष्यन्नाह इति। षट्संज्ञा कार्यं वर्तते लुक्, तद् अग्रे कथयिष्यते। परन्तु तत्र को नाम लुक् इति विषये आदौ स्पष्टीक्रियते। तदर्थं सूत्रमस्ति, प्रत्ययस्य लुक्ष्लुलुपः इति। वयं जानीमः, पश्यन्तः स्मः, प्रथमाध्यायस्य प्रथमपादस्य 61तमम् इदं सूत्रं भवति। एवं किल, तत्र प्रत्ययस्य इति षष्ठ्यन्तं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। लुक्ष्लुलुपः इति प्रथमाविभक्तेः बहुवचनान्तं रूपं भवति। लुक् च श्लुश्च लुप् च लुक्ष्लुलुपः, एवं खलु। इतरेतरयोगद्वन्द्वसमासः अत्र भवति, प्रथमाविभक्ते बहुवचनमित्युक्तमेव। प्रकृते किम् अनुवर्तते, किम् अनुवर्तते इति व्याख्यातारं पश्यामः। कथयति, अदर्शनं लोपः इत्यतः अदर्शनम् इत्यनुवर्तते। तस्मात् सूत्रात् अदर्शनम् इत्यस्य पदस्य अनुवर्तनं भवति। समीचीनम्। कथयति, प्रत्ययस्य अदर्शनं लुक् श्लु लुप् संज्ञं स्यादित्यर्थः। प्रत्ययस्य अदर्शनं यद्भवति तस्य लुक् इत्यपि नाम भवति, श्लु इत्यपि नाम भवति, लुप् इत्यपि नाम भवति, लोपः इत्यपि नाम भवति। प्रत्ययस्य अदर्शनं, न दर्शनम् अदर्शनं, तच्च सूत्रमस्माभिः पूर्वं विस्तरेण पठितं। न दर्शनम् अदर्शनं, यद् अदर्शनं वर्तते तस्य चत्वारि नामानि आहत्य तर्हि निष्पन्नानि। किं, लोपः, लुक्, श्लु, लुप्, एवं खलु। तर्हि तत्र अदर्शनम् इत्यस्य एकमेव नाम पर्याप्तं खलु। लोपः इति एतावदेव उक्त्वा तत्र पर्याप्तः भवति खलु। तस्य पुनः पर्याय नाम्नां रचनं किमर्थम् इदम् अदर्शनं लुक् भवति, पुनः इदम् अदर्शनं श्लु अपि भवति, इदम् अदर्शनं लुप् अपि भवति। कुतः एवं वक्तव्यं? श्लुः, लुक् श्लुः लुप्, एवं किल। तस्य तु प्रयोजनम् अग्रे ज्ञास्यते। व्याख्याता सद्यः तत्र किञ्चित् प्रामाण्यम् आदाय अथवा प्रसङ्गानुरोधेन किञ्चित् कथयन् अस्ति। विशेषस्तु तत्तत् प्रकरणे अग्रे अस्माभिः ज्ञास्यते। कथयति, एवं सति एकस्य एव प्रत्ययादर्शनस्य तिस्रोऽपि संज्ञाः स्युः। तिस्रः संज्ञाः भवन्ति। चतुर्थी तु गतसूत्रे पठिता लोपसंज्ञा, एवं खलु। कथयति, ततश्च हन्तीत्यत्र शब्लुकि श्लौ इति द्वित्वं स्यात् इति, एवं खलु। नाम
इदानीम् अदर्शनस्य तिस्रः संज्ञाः उच्यमानाः वर्तन्ते खलु। अतः इदानीं तत्र अनिष्टताः काश्चन जायमानाः वर्तन्ते। नाम एतादृशः अर्थः लब्धः, नाम प्रत्ययस्य अदर्शनं लुक् संज्ञं स्यात् इति अर्थः प्रतीयते इत्युक्तं। पश्यन्तु, अयमेव अर्थः इति नास्ति, अत्र अवधानं कुर्वन्तु। इति अर्थः सूत्रं दृष्ट्वा प्रतीयते, अयमेव अर्थः इति नास्ति। अर्थस्तु विशेषरीत्या वक्ष्यते, करिष्यते अग्रे। एवं खलु। तर्हि तत्र कथयति, एवं सति, तदेव पुनः एतां पङ्क्तिं पश्यन्तु। एवं सति एकस्य एव प्रत्ययस्य अदर्शनस्य तिस्रोऽपि संज्ञाः स्युः। नाम यत् प्रत्ययस्य यत्र क्वापि अदर्शनं जायमानं वर्तते तस्य अदर्शनस्य सर्वाः इमाः संज्ञाः भवेयुः। सः तद् अदर्शनं लुक् अपि अस्ति, तदर्शनं श्लूरपि वर्तते, तद् अदर्शनं लुप् अपि वर्तते। परन्तु तथा यदि स्यात् तर्हि अनिष्टता का स्यात्? पश्यन्तु, ततश्च हन्ति इत्यत्र शब्लुकि श्लौ इति द्वित्वं स्यात्। हन् धातुः वर्तते, तस्य धातोः वर्तमानकाले लट्लकारे प्रथमपुरुषस्य एकवचने हन्ति इति क्रियापदं भवति। हन्ति, हन्ति। अत्र अधिप्रभृतिभ्यः शपः इत्यनेन शपः लुक् भवति, मध्ये विकरणप्रत्ययः आगच्छति। यथा भवति इत्यत्र मध्ये विकरणप्रत्ययः आगच्छति खलु, तद्वद् प्रकृतेपि मध्ये विकरणप्रत्ययः आगच्छति, परन्तु तस्य अधिप्रभृतिभ्यः शपः इत्यनेन लुक् भवति। समीचीनम्। तत्र लुकि सति, इदं लुक् अपि अदर्शनम् अस्ति खलु। लुक् अर्थात् अदर्शनं, तस्य अदर्शनस्य तिस्रः अपि संज्ञाः इदानीं लब्धा वर्तते। नाम एतादृश अर्थप्रतीतिद्वारा अयं लुक् इदानीं, नाम इदम् अदर्शनम्, अधुना शपः अदर्शनम्, अधुना लुक् तु अस्ति एव। अधिप्रभृतिभ्यः शपः इति तत्र निक्षत्रियार्षणितो निर्गुणीयो इत्यतः लुक् इत्यनुवर्तते, अतः शब् लुक् इत्युच्यते। तेन अधिप्रभृतिभ्यः शपः, यतः अदादिगणस्थः अयं धातुः भवति, अतः। समीचीनं। तर्हि शब्लुकि, तर्हि अस्ति सः लुक्, नाम तद् अदर्शनम् अस्ति लुक्, परन्तु तस्य तिस्रः अपि संज्ञाः सम्पन्नः इति कृत्वा तद् अदर्शनम् इदानीं श्लुः अपि वर्तते। यद्यपि सूत्रेण तु लुक् विहितः, लुगपि प्रत्ययादर्शनं, श्लुरपि प्रत्ययादर्शनं, लुबपि प्रत्ययादर्शनम् इत्येवं खलु। तर्हि प्रकृते यः शप् वर्तते तस्य अदर्शनं क्रियते, किमुक्त्वा लुकं कृत्वा, परन्तु अदर्शनस्य तु तिस्रः संज्ञाः, किं चतस्रः संज्ञाः सम्पन्नाः वर्तन्ते। तर्हि अयं शब् श्लूरपि वर्तते। तथा चेत् श्लौ इति द्वित्वं स्यात्। श्लौ इत्यनेन सूत्रेण जुहोति इत्यादिषु श्लौ इत्यनेन द्वित्वं क्रियते खलु। प्रकृते अपि धातोः द्वित्वं स्यात्। हन् हन्ति, ह हन्ति, हहन्ति, अथवा अभ्यास कार्यादि जाते सति जहन्ति इति अनिष्टं रूपं स्यात्। यदि एकस्य एव अदर्शनस्य इमाः तिस्रः अपि संज्ञाः सन्ति इति अर्थप्रतीतिं वयं बुद्धौ स्थापयामः, अथवा एतादृशार्थप्रतीत्या एवं रीत्या अनिष्टताः तत्र जायन्ते इति भावः। एवं खलु। तर्हि तत्र उच्यते एका अनिष्टता एषा, अपरा अनिष्टता का? अग्रे कथयति। जुहोति इत्यादौ श्लौ सति, जुहोति इत्यत्र श्लुः भवति, विकरणप्रत्ययस्य श्लुः भवति। अत्रापि शबेव आगच्छति विकरणप्रत्ययः, परन्तु तस्य श्लुः भवति। श्लुः नाम अदर्शनं, प्रत्ययस्य अदर्शनं। तर्हि तद् अदर्शनं न केवलः श्लुसंज्ञकः एव, जुहोत्यादिभ्यः श्लुः इत्यनेन श्लुः उच्यते, परन्तु सः इदानीं लुक् संज्ञकोऽपि वर्तते, लुप् संज्ञकोऽपि वर्तते।
तर्हि अत्र विद्यमानम् इदम् अदर्शनं लुगपि वर्तते। लुक् अस्ति इति कृत्वा उतो वृद्धिर्लुकि हलिः इति वृद्धिः स्यात्। नाम एतेन जुहोति इत्यत्र वृद्धिः स्यात्। ओकारस्य औ इति श्रूयेत, जुहौति इति अनिष्टं रूपं स्यात्। उतो वृद्धिर्लुकि हलि इत्यनेन सूत्रेण। समीचीनम्। अग्रे कथयति अतो नैवमर्थः। अतः एतादृशः अर्थः न ग्राह्यः। कीदृशः? यः अर्थः सूत्रम् उपरिष्टात् दृष्ट्वा प्रतीयते। किम्? प्रत्ययादर्शनं लुक् श्लु लुप् संज्ञं स्यात् इति अर्थः प्रतीयते इति उक्तं खलु। प्रतीयते, सः अर्थः न, परन्तु सः प्रतीयमानः अस्ति सः अर्थः, परन्तु तथा अर्थः नास्ति अत्र। अत्र अर्थकरणे अस्ति कश्चन विशेषः। सः कः विशेषः इति चेत् अग्रे कथयति किन्तु लुक्ष्लुलुप इत्यावर्तते। यथा भवन्तः स्मरेयुः अस्माभिः तत्र अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रपठनवेलायां लुक्ष्लुलुपः इत्यस्य पदस्य आवृत्तिः खलु कृता। तद्वत् प्रकृते अपि लुक्ष्लुलुपः इत्यस्य आवर्तनं भवति। नाम एकवारम् इतोपि तत्पदं तत्र उच्यते, पठ्यते। यथा तत्र कस्य आवर्तनं कृतं? तस्मिन् सूत्रे प्रत्यय इति शब्दस्य। अतः एव एवम् अर्थः तत्र लब्धः। तत्र धातुं प्रत्ययं प्रत्ययान्तं च वर्जयित्वा अर्थवच्छब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात्। प्रत्ययं प्रत्ययान्तं च वर्जयित्वा इति एतादृशः अर्थः तत्र अत एव लब्धः। समीचीनम्। कथयति लुक्ष्लुलुप इत्यस्य आवृत्तिः कृता। तदनन्तरं पश्यन्तु अग्रे। ततश्च लुक्ष्लुलुप् इत्युच्चार्य विहितं प्रत्यय अदर्शनं यथासङ्ख्यपरिभाषया क्रमात् लुगादिसंज्ञं स्यात् इति लभ्यते इति। अतः नोक्तसङ्करः इति अभिप्रेत्य आह। एवं खलु। सङ्करः जायमानः आसीत् खलु। अन्यथा लुगपि श्लुः जायमानः आसीत्, श्लुरपि लुग् जायमानः आसीत्, अथवा लुप् जायमानः अस्ति, अथवा लुपपि श्लुः जायमानः अस्ति, अथवा लुक् जायमानः अस्ति। तथा भवति चेत् अनिष्टता भविष्यति। परन्तु एतां पङ्क्तिं पुनः पश्यन्तु। किं? ततश्च लुक्ष्लुलुप् इति उच्चार्य विहितं प्रत्यय अदर्शनं। नाम एतत् शब्दम् आदाय विहितं यत् प्रत्ययस्य अदर्शनं यथासङ्ख्यपरिभाषया क्रमात् लुगादिसंज्ञं स्यात् इति लभ्यते। नाम यत्र लुक् इति शब्दम् उच्चार्य प्रत्ययस्य अदर्शनं विहितं तद् लुगेव, तन्न श्लुः न च लुप्। यत्र श्लु इति शब्दम् उच्चार्य प्रत्ययस्य अदर्शनं विधीयमानं वर्तते तददर्शनं श्लुरेव, न तु लुक् न च लुप्। यत्र च लुप् इति शब्दम् उच्चार्य प्रत्ययस्य अदर्शनं विधीयमानं वर्तते तद् अदर्शनं लुबेव, न तु लुक् अथवा न च श्लुः इति अभिप्रायः। सम्यक्। अतो नोक्तसङ्करः। अतः इदं साङ्कर्यं, सङ्करदोषः यः पूर्वमस्माभिः हन्ति जुहोति इत्यादौ पठितः सः न भवति इत्यत आह कथ्यते। लुक्ष्लुलुप् शब्दैः मूले पश्यन्तु। लुक्ष्लुलुप् शब्दैः कृतं प्रत्ययादर्शनं, नाम प्रत्ययस्य अदर्शनं यत् कृतं भवति तत् क्रमात् तत् संज्ञं स्यात्। तत् संज्ञं स्यात् नाम लुक्ष्लुलुप् संज्ञं स्यात्। लुक् शब्दम् उच्चार्य
लुक् संज्ञकः एव भवेत्, न तु श्लु संज्ञकः न च लुप् संज्ञकः। श्लुशब्दम् उच्चार्य कृतं प्रत्ययस्य दर्शनं श्लु संज्ञकम् एव भवेत्, न तु लुक् संज्ञकं न च लुप् संज्ञकं। लुप् शब्दम् उच्चार्य कृतं प्रत्ययस्य अदर्शनं लुप् संज्ञकम् एव भवेत्, न तु लुक् संज्ञकं न च श्लु संज्ञकम् इति अभिप्रायः। इति च एतादृशः अपेक्षितः अर्थः तत्र प्रत्ययस्य लुक्ष्लुलुपः इति सूत्रस्य लुक्ष्लुलुपः इति पदस्य आवृत्त्या अस्माभिः ज्ञायते। अर्थात् द्विः इदं लुक्ष्लुलुपः इति पदं पठ्यते, तस्मात् सूत्रे द्विः एतयोः उपस्थितिः भवति। लुक्ष्लुलुपशब्दैः इति एकं, तत्तत्संज्ञं नाम तत्तत्संज्ञं नाम लुक्ष्लुलुप् संज्ञं, तत्तत् इत्यनेन लुक्ष्लुलुप् इति ज्ञातव्यम् इति भावः। इति उक्त्वा अग्रे कथयति व्याख्याता। फले लुक् जुहोत्यादिभ्यः श्लुः जनपदे लुपु इत्यादि विधिप्रदेशेषु अस्य सूत्रस्य शाटकं वयः इतिवत् भाविसंज्ञाविज्ञानात् न अन्योन्याश्रयदोषः। अत्र अस्ति कश्चन विशेषः। एकः अन्योन्याश्रयदोषस्तु अस्माभिः हलन्त्यम् उपदेशे क्षन्तव्यः, किं तद् प्रत्याहारविधायकं सूत्रम् आदिरन्त्येन सहेता, हलन्त्यम् आदिरन्त्येन सहेता इत्यत्र एकः अन्योन्याश्रयदोषः पठितः, तस्य च परिहारः दृष्टः। प्रकृतेपि एकः अन्योन्याश्रयदोषः भवति, परन्तु तस्य युक्त्या निवारणं क्रियते सम्यक्। तत्र एवं रीत्या सन्देहः उत्तिष्ठति यत् प्रत्ययस्य यद् अदर्शनं वर्तते तस्य लुगादयः संज्ञाः तावत्पर्यन्तं न भवन्ति यावत्पर्यन्तं प्रत्ययस्य अदर्शनं न जायेत, एवं खलु। अपि च यावत्पर्यन्तं प्रत्ययस्य अदर्शनं न भवति तावत्पर्यन्तं लुगादयः संज्ञाः न भवन्ति, एवं किल। अन्योन्याश्रयः अत्र कथम् इति आदौ अवगन्तव्यं सम्यक्तया। तदेव नाम यावता प्रत्ययस्य अदर्शनं न स्यात् तावता लुक् संज्ञा न स्यात्, एवं खलु। यावता लुक् न स्यात् तावता प्रत्ययस्य अदर्शनं न स्यात् इत्येव अत्र अन्योन्याश्रयः वर्तते। अन्योन्याश्रयश्च दोषः वर्तते। अतः तस्य समाधानं निवारणं च इत्थमुच्यमानं वर्तते। पश्यन्तु व्याख्याता। फले लुक् जुहोत्यादिभ्यः श्लुः जनपदे लुप् इत्यादि विधिप्रदेशेषु एते विधिप्रदेशाः वर्तन्ते, यत्र लुकः श्लोः लुपश्च विधानं क्रियते। अस्य सूत्रस्य शाटकं वयः इति। इति वत् भाविसंज्ञाविज्ञानात् नान्योन्याश्रयदोषः, नाम अन्योन्याश्रयदोषः न भवति इति, एवं खलु। अस्य सूत्रस्य शाटकं वयः इति कथयामः खलु। तत्र प्रकृते वयः नाम वयनं, नाम शाटकानां निर्माणं कुर्मः खलु यन्त्रेषु। तर्हि प्रकृते शाटकस्य वयनं सम्भवति चेत् सूत्रम् अस्ति, शाटकं सम्भवति चेत् वयनम् अस्ति। अतः वयनक्रिया अपि च सूत्रात्मकं यत् शाटकं वर्तते तस्य निर्माणक्रिया, तस्य निर्माणं, तस्य अस्तित्वम्, अनयोः मध्ये अपि तत्र अन्योन्याश्रयदोषः भवति इति व्याख्याता अत्र निदर्शनम् एकं दत्तं वर्तते। तर्हि तत्र तु सूत्रं भवति, सूत्रस्य वयनं भवति, तदनन्तरं शाटकं लभ्यते इति। शाटकं तु तत्र भविष्यति, अतः अन्योन्याश्रयः तत्र न भवति। एवमेव प्रकृते अपि तत्र लुक् श्लु लुप् इमाः संज्ञाः भविष्यन्ति,
एवं खलु भविष्यन्ति अग्रे इति कृत्वा भाविसंज्ञाविज्ञानादेव प्रकृते अन्योन्याश्रयदोषः न भवति इति। नाम दोषः अत्र उपस्थितः चेदपि इति भाति तस्य संज्ञाः विहिताः वर्तन्ते अग्रे एषु सूत्रेषु फले लुक् जुहोत्यादिभ्यः श्लुः जनपदे लुप् एषु स्थलेषु संज्ञाः विहिताः वर्तन्ते। यदि तु संज्ञानां विधानमेव न स्यात् तर्हि कदाचित् अन्योन्याश्रयदोषः तत्र उपस्थितः एव भवति। परन्तु संज्ञाः विहिताः वर्तन्ते, अग्रे सूत्रैः वक्ष्यन्ते। तेषां सूत्राणां पठनेन ताः संज्ञाः ताः विधयः के विधयः लुक्ष्लुलुप् विधयः अग्रे वक्ष्यन्ते। अतः इति भाविसंज्ञाविज्ञानात् नाम अग्रे इमे तत्र वक्ष्यन्ते इति कृत्वा प्रकृते अन्योन्याश्रयदोषः नास्ति इति। नाम तदेव भाविसंज्ञाविज्ञानादेव अत्र अन्योन्याश्रयदोषस्य परिहारः उच्यते इति भावः। समीचीनम् इति यद्यपि मूले अयं विषयः नोक्तः तथापि प्रकृते मूले अनुक्तोऽपि विषयः उद्ग्रन्थस्थः विषयः कश्चन अत्र उपात्तः प्रदत्तः। नाम दर्शनं प्रत्ययस्य आदौ अत्र बोध्यते, विधानं तु लुक्ष्लुलुप् इत्येतेषां विधानं तु अग्रे करिष्यते। तत्र व्याकरणशास्त्रे भाविन्यः संज्ञाः नाम भविष्यमाणसंज्ञाः याः भवन्ति, याः अग्रे क्रियन्ते अथवा यानि विधानानि अग्रे क्रियन्ते तेषाम् आश्रयणमादायापि तत्र कार्याणि क्रियन्ते। अतः प्रकृते अन्योन्याश्रयदोषस्य उपस्थितिः तस्य च परिहारः कश्चन अत्र व्याख्यात्र उक्तः वर्तते तावदेव। अस्तु अग्रे कथयति तदेवं कतिशब्दस्य षट्संज्ञायाम् एवं खलु केन डति च इत्यनेन षट्संज्ञा कृता एवं खलु षट्संज्ञायां षड्भ्यो लुक् इति। लुक् नाम कः भवति, प्रत्ययस्य अदर्शनेषु एव कश्चन लुक् भवति इति उक्तम्। इदानीम् अग्रे सूत्रम् अस्ति उच्यमानं षड्भ्यो लुक्। षड्भ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं रूपं भवति इति। षट् इति शब्दस्य यतः षट् इति काचित् संज्ञा अस्माभिः पठिता। लुक् इति प्रथमान्तं वर्तते, प्रथमाविभक्तेः एकवचनान्तं वर्तते, विधीयमानं च इदं वर्तते। प्रकृते जश्रसोः शिः इति अनुवर्तते, व्याख्याता कथयति जश्रसोः इत्यनुवर्तते। नाम जश्रसोः शिः इत्यतः जश्रसोः इत्यस्य पदस्य अनुवर्तनं भवति इत्यर्थः। तदाह षड्भ्यः परयोः इत्यादिना मूले पश्यन्तु षड्भ्यः परयोः जश्रसोर्लुक् स्यात्। नाम षट्संज्ञकाः ये सन्ति एवं किल। षट्संज्ञा च अस्माभिः डत्यन्तानां पठिता वर्तते। षणान्ता षट् इत्यपि एकम् अन्यदपि सूत्रं वर्तते, तद् अग्रे पठिष्यते यथाक्रमम्। षकारान्ता या संख्या वर्तते, नकारान्ता च या संख्या वर्तते तस्याः षट् इति संज्ञा भवति। परन्तु डत्यन्तसंख्याशब्दः यः वर्तते तस्यापि षट् संज्ञा भवति इति। तर्हि षट्संज्ञकः कतिशब्दः लब्धः एव वर्तते, ततः परतः जस् अस्ति अथवा शस् अस्ति तस्य लुक् भवति, लोपः भवति। का स्थितिः लभ्यते? कति प्रथमाविभक्तेः तत्र बहुवचने नित्यबहुवचनान्तः खलु अयं शब्दः। प्रथमायां विभक्तौ कति, द्वितीयायां विभक्तावपि कति इत्येव शब्दः तत्र उपलब्धः भवति। सम्यक् कथयति अग्रे जसि लुप्ते अपि, जसि च इति गुणमाशङ्कितम् आह। यद्यपि कतिशब्दः सिद्धः, परन्तु अत्र कतिशब्दव्याजेन शास्त्रान्तरस्य प्रवृत्तिं
तस्य च निवृत्तिं कथयन्नस्ति। तेन नाम कतिशब्दं पुरस्कृत्य प्रकृते प्रत्ययलक्षणम् अपि च प्रत्ययलक्षणस्य निर्दिष्टे स्थले निषेधः इति विषयद्वयम् अग्रे अस्माकं कृते बोधयन्नस्ति ग्रन्थकारः। अतीव तत्र सूक्ष्मतया एते विचाराः अस्माभिः अवगन्तव्याः। तेन तत्र शास्त्रे यत्र यत्र अपि अग्रे प्रत्ययलक्षणचर्चा उपस्थिता भविष्यति तत्र अस्माकं विषयाणां स्पष्टता भविष्यति। सम्यक् कतिशब्दः यद्यपि सिद्धः परन्तु तत्र अन्याः विप्रतिपत्तयः आपत्तयः प्रकट्यमानाः वर्तन्ते, तासां तत्र समाधानं वक्ष्यते। तद्धि एवं कथयति। जसि लुप्तेऽपि जसि च इति गुणमाशङ्कितुमाह। नाम जस् लुप्तः, शसपि लुप्तः, परन्तु जसि अयं विचारः क्रियमाणः वर्तते। तर्हि जसि च हरयः इत्यत्र जसि च इति पठितं खलु। जसि परतः हरि इत्यत्र विद्यमानस्य इकारस्य गुणः भवति। हरे अस् अयादेशः हरय अस् हरयस् सस्य ऋत्वविसर्गे सति हरयः इति रूपं तत्र सिद्धं भवति। एवं खलु। कथयति सूत्रम् अस्ति। प्रत्ययलोपे प्रत्ययलक्षणं नाम येन गुणः सम्प्राप्तः भवति प्रत्ययलक्षणेन तत् प्रत्ययलक्षणविधायकम् इदं सूत्रमग्रे उच्यमानं वर्तते। प्रत्ययलोपः प्रत्ययलोपे इति शब्दः इति पदं सप्तमीविभक्तेः एकवचने वर्तते। प्रत्ययलोप इति अकारान्तस्य सप्तम्यन्तमिदं पदं भवति। एवं खलु। प्रत्ययस्य लोपः प्रत्ययलोपः। षष्ठी तत्पुरुषसमासः अत्र भवति। तस्मिन् प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्य विग्रहं कथयति। प्रत्ययः लक्षणं निमित्तं, लक्षणं नाम निमित्तं, निमित्तं नाम कारणं। प्रत्ययः लक्षणम् अर्थात् निमित्तं यस्य तत् प्रत्ययलक्षणं नाम प्रत्ययः निमित्तं भवति यस्य कस्यापि विधेः तादृशं प्रत्ययः निमित्तं यस्य तत् प्रत्ययलक्षणं भवति। सम्यक्। अग्रे कथयति प्रत्ययस्य लोपे सति प्रत्ययनिमित्तकं कार्यं स्यादित्यर्थः। नाम प्रत्ययः लुप्तश्चेत् तर्हि प्रत्ययं निमित्तीकृत्य यत् कार्यं भवति स्म तत् कार्यं तस्मिन् लुप्ते सत्यपि भवति इति भावः। फलितमाह प्रत्यये लुप्तेऽपि इत्यादिना मूले पश्यन्तु। प्रत्यये लुप्ते अपि तदाश्रितं कार्यं स्यात्। प्रत्ययः लुप्तश्चेदपि तदाश्रितं कार्यं तत्र भवति इति। यथा जस् प्रत्ययः लुप्तश्चेदपि जस् प्रत्ययम् आश्रित्य तस्मिन् जसि सति यत् कार्यं भवति स्म तत् तस्य लोपे सत्यपि भवति इति भावः। एवं खलु। लोपः नाम अदर्शनं। लुक्ष्लु लुप् एते विधयः अपि लोपस्य एव नामान्तरभूताः वर्तन्ते। अदर्शनम् एव। एवं खलु। तर्हि तदेव जसि च इत्यनेन गुणः प्राप्तः भवति। तदपि अग्रे वक्ष्यति, मूले एव वक्ष्यति। ततः पूर्वं किं कथयन्नस्ति व्याख्याता इति पश्यामः। स्थानिवद्भावादेव सिद्धे अल्विध्यर्थमिदं सूत्रम्। एवं खलु। प्रत्ययस्य षड्भ्यो लुक् इत्यनेन कः आदेशः कृतः? लुक् इति आदेशः कृतः। तर्हि आदेशः कः? लुक्। स्थाने कः? जस्। स्थानिवद्भावेन एव लुक् जस्वत् स्यात्। अतः जसि परतः गुणः प्राप्तः भवति खलु। यद्यपि अत्र गुणः नापेक्षितः तस्य तु निवृत्तिः अग्रे करिष्यते, परन्तु यत्र यत्र प्रत्ययलक्षणं समाश्रित्य
कार्याणि उच्यन्ते तत्रत्यः अयं विषयः। यथा राजपुरुषः, राजन् ङस् पुरुषसु ङस् लुप्यते, तत्र न लोपः प्रातिपदिकान्तस्य इत्यनेन राजन् इत्यस्य नकारस्य लोपः क्रियते। कुतः? प्रत्ययस्य श्रवणं विना अथवा प्रत्ययस्य उपस्थितेः विना कथं तस्य राजन् इति प्रातिपदिकस्य पदसंज्ञा अपि स्यात्, या च न लोपः प्रातिपदिकान्तस्य इत्यस्मै सूत्रायापेक्षिता भवति इति चेत् तत्र प्रत्ययलक्षणत्वेन उच्यते। तत्तु उदाहरणं, प्रकृते तु अस्माकं प्रत्युदाहरणम् उपस्थितं वर्तते। नाम कति इत्यत्र प्रत्ययलक्षणमाश्रित्य यत् कार्यं तन्नापेक्षितं, तस्य निषेधः अग्रे वक्ष्यते। परन्तु एतद्व्याजेन प्रत्ययलक्षणम् अत्र बोध्यमानं वर्तते अस्माकं कृते। तत्रैव कथयति स्थानिवद्भावेन स्थानिवद्भावादेव सिद्धे अल्विध्यर्थम् इदं सूत्रं। नाम अल्विधावपि तत्र आदेशः स्थानिधर्मं प्राप्नुयात् तदर्थम् इदं सूत्रम्। एवं खलु यत्र प्रत्ययसाधारणं रूपं प्रयोजकं तदेव कार्यं प्रत्ययलोपे सति भवतीति नियमार्थं चेति भाष्यादिषु स्पष्टम्। अल्विध्यर्थं तत्र अल्विधौ अपि स्थानिवद्भावः भवतु, तादृशम् उदाहरणं तु अत्र न प्रदत्तं। यत्र आगमिष्यति तत्र द्रक्ष्यामः। यत्र अचः परस्मिन् पूर्वविधौ इत्यस्यापि प्रवृत्तिः न सम्भवति। एवं खलु, तस्य उदाहरणं तु यत्र आयास्यति तत्र द्रक्ष्यामः। समीचीनं। कथयति यत्र प्रत्ययसाधारणं रूपं प्रयोजकं, प्रत्ययस्य साधारणं रूपं यद् भवति प्रयोजकं यच्च भवति तदेव कार्यं प्रत्ययलोपे सति भवति, तदेव कार्यं तत्र प्रत्ययलोपे सत्यपि भवति इति कार्यं भवति इति नियमार्थम्। एवं खलु, प्रत्ययसाधारणं रूपं प्रयोजकं यत् कार्यं तदेव कार्यं यदा प्रत्ययलोपे सत्यपि भवति, तदेव कार्यं प्रत्ययलोपे सत्यपि भवति इति एतस्य नियमस्य कृते अयं इदं सूत्रम् उच्यते इति भाष्ये अथवा भाष्यादिग्रन्थेषु प्रौढग्रन्थेषु अपि स्पष्टतया उक्तं वर्तते। किमपि नास्ति, तदेव लुप्तः यः प्रत्ययः वर्तते तस्मिन् लुप्ते सत्यपि तस्य अलोपावस्थायां तं प्रत्ययमाश्रित्य यत् कार्यं भवति स्म तत् कार्यं तस्य लोपानन्तरमपि भवति, तस्य दर्शनानन्तरमपि भवति इति सूत्रस्य अर्थः। प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्य। समीचीनं। तर्हि तेन किं जातं प्रकृते तदेव कथयति। नाम इति जसि चेति मूले पश्यन्ति, इति जसि च इति गुणे प्राप्ते प्रकृते जसि परतः अजन्तस्याङ्गस्य गुणः स्यात् इति उच्यते खलु, इति पठितं खलु हरये इत्यत्र। तेन सूत्रेण प्रकृतेऽपि गुणः प्राप्तः भवति। गुणः यदि प्राप्तः तर्हि कते पुनः प्रत्ययलक्षणमाश्रित्य तत्र पुनः प्रत्ययलक्षणमाश्रित्य अयादेशोऽपि तस्य स्यात्। कतय इति प्रथमाविभक्तेः बहुवचने कतय इति रूपं स्यात्। तादृशम् अनिष्टं रूपं तु नापेक्षितम्। अन्यथा कतीति अपेक्षितं कथं सिद्ध्येत् तदेव कथयति। अनेन सूत्रेण लुप्तं प्रत्ययमाश्रित्य जसि च इति गुणे प्राप्ते इत्यर्थः। जसि च इत्यनेन गुणः सम्प्राप्तो भवति इति। एवं खलु, तर्हि एवं रीत्या अयं दोषः अत्र अस्माकं पुरतः उपस्थितः जायते प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रं पुरस्कृत्य। प्रकृते सूत्रस्य अपेक्षा नास्ति इति कृत्वा सूत्रं व्यर्थम् इति तु न शङ्कनीयं। यतः वयं सूत्रस्य प्रकृते कति इत्यत्र सम्प्राप्तिव्याजेन अवगमनं कुर्वन्तः स्मः। सा च शैली अस्ति ग्रन्थकारस्य। अस्य उदाहरणानि तु यथा मया उक्तमेव राजपुरुषः इति संक्षेपेण उक्तं, विशेषेण तत्र शास्त्रे बहुत्र
प्रत्ययलक्षणस्य प्रयोजनं भविष्यति। अतः सम्यक्तया अत्र बुद्धौ अयं विषयः अवधारणीयः। अद्यतनपाठे तावत् एतावानेव विशेषः अस्माभिः चर्च्यते। अग्रिमं सूत्रं प्रत्ययलक्षणस्य निषेधः विधायकं सूत्रं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टषष्टितमः पाठः अथवा अष्टषष्टः पाठः सम्पन्नतां गतः, अथवा अष्टाषष्टितमः पाठः वा सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।